ॐ वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः विश्वसृड्विश्वसंहर्ता विश्वप्राणो विराड्वपुः शेषाद्रिनिलयो शेषा भक्तदुःखप्रणाशनः शेषस्तुत्या शेषशायी विशेषज्ञो विभुस्वभुः विष्णुर्जिष्णुश्च वर्धिष्णुरुत्सहिष्णुः सहिष्णुका भ्राजिष्णुश्च ग्रहिष्णुश्च वर्धिष्णुश्च वरिष्ठुका कालायन्ता कालगोप्ता कालकालान्तकोकिलः कालगम्या कालकण्ठा वन्द्या कालकलेश्वरः शम्भो स्वयंभुरम्भोजा नाभिस्तम्भितवारिधि अम्बोधिनन्दिनी जानी शोणाम्भोजपदप्रभः कम्बुग्रीवा शम्बरारी रूपशम्बरजेक्षणः बिम्बाधरो बिम्बरूपी प्रतिबिम्बक्रियातिकः गुणावान् गुणगम्यच्च गुणातीता गुणप्रिया दुर्गुणाध्वंसकृत्सर्वा सुगुणो गुणभासकः परेशा परमात्मा च परञ्ज्योति परागतिः परं पदं वियद्वासा परपर्या शुभप्रदः ब्रह्माण्डगर्भब्रह्मण्यो ब्रह्मसृड्ब्रह्मबोधितः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्मचर्यापरायणः सत्यव्रतार्थसन्तुष्टा सत्यरूपी जशाङ्गवान् सोमका प्राणहरी च नीतं नायोब्धिसञ्चरः देवासुरावरस्तुत्या पतन्मन्दरधारका धन्वन्तरी कच्छपाङ्गा पयोनिधि विमन्तकः अमरामृतसन्दाता धृतसम्मोहिनी वपुः हरमोहकमायावी रक्षसन्दोहभञ्जनः हिरण्याक्षाविधारी च यज्ञो यज्ञविभावनः यज्ञयोर्विसमुद्धार्ता लीलाक्रोडा प्रतापवान् दण्डकासुरविध्वंसी वक्रदंष्ट्राक्षमातरः गन्धर्वाशापहरण पुण्यगन्धो विचक्षणः करालवक्त्रसोमार्का नेत्रषड्गुणवैभवः श्वेतगोनीगुनिधभ्रुर्गुरध्वनिविभ्रमः द्राघियान्नीलकेशी च जाग्रदम्बुजलोचना गृणावान् गृणिसम्मोहो महाकालग्निदीतिः ज्वालकरालवदनो महोल्काकुलवीक्षणा सटा निर्भिन्नमेघौ दंष्ट्रारुव्याप्तदिक्तटः उच्छ्वासा कृष्णभूतेशो निःश्वासत्यक्तविश्वसृट् अन्तर्भमज्जगद्धर्भो नन्तो ब्रह्मकपालहृत् उग्रो वीरो महाविष्णुर्ज्वलनः सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्यो मृत्युसनातनः सबस्तम्भोद्भवो भीमो शिरोमाली महेश्वरः द्वादशादित्यचूडाला कल्पधूमासटच्छवी हिरण्यघोरस्थलभिन्नकसिंहमुखो नगः प्रह्लादवरदो धीमान् भक्तसङ्गप्रतिष्ठतः ब्रह्मरुद्रादिसंसेव्या सिद्धसाध्यप्रपूजितः लक्ष्मी नृसिंहो देवेशो ज्वालजिह्वान्त्रमालिका खड्गी केटी महेश्वासी कपाली मुसलीहली पाशी शूली महर्बाहुर्रग्नो रोगुलङ्कुटः मौञ्जीयुक्छत्रकोदण्डी कृष्णाजीनतरो वटुः अधीता वेदवेदान्तोद्धारको ब्रह्मनैष्टिकः
अहीनाशयनप्रीत आदितेयो नगो हरिः संवित्प्रिया सामवेद्यो बलिभीष्मा प्रतिष्ठितः बलिकाक्षितपादाब्जो विन्ध्यावलिविमानितः त्रिपादा भूमिस्वीकर्ता विश्वरूपा प्रदर्शकः धृतत्रिविक्रमस्वाङ्घ्रि नखभिन्नाण्डकर्परः पज्जाता वाहिनीधारा पवित्री तदजगत्त्रया विधिसम्मानितपुण्यो दैत्ययोद्धो जयोजितः सुराराज्यप्रदा शुक्रा मदहृत्युद्गतीश्वरः जामदग्न्याकुटारी च कर्तवीर्याविदारणः रेणुकाया शिरोहरि दुष्टक्षत्रियमर्दनः वच्चस्वी दानशीलच्च धनुष्मान् ब्रह्मवित्तमः अच्युतग्रासमग्रच्च न्यग्रोधो दुष्टनिग्रहः कविवंशा समुद्भूतो राघवो भरताग्रजः कौसल्यातनयो रामो विश्वामित्रा प्रियङ्करः ताटकारी सुबहुघ्नो बालातिबलमन्त्रवान् अहल्या शापविच्छेदी प्रविष्टा जनकालयः स्वयंवरसभा संस्था ईशा चापा प्रभञ्जनः जानकी परिणेता च जनकादिसंस्तुतः जमदग्नितनूजाता योद्धयोध्यादिपाग्रणी पितृवाक्या प्रतिपालास्तक्यराज्या सलक्ष्मणः ससितच्छित्रकूटस्थो भरताहितराज्यकः काकदर्पा प्रहर्ता च दण्डकारण्यवासकः पञ्चवट्यं विहारी च स्वधर्मा परिपोषकः विराधः गस्त्यमुख्या मुनिसम्मानिता पुमान् इन्द्रचापाधरा खड्गाधरच्छाक्षयसायकः करातङ्को दूषणस्त्री शिरस्करी पूर्वशुः ततः शूर्पणखाना साचेतावल्कलाधारकः जटावार्पन्नशालस्थो मारीचाबलमर्दकः पक्षिराट्कृत्संवादो रवितेजा महाबलः शबर्यानीतफलाभुक् हनुमतर्पितोषितः सुग्रीवाभयदो दैत्या कायक्षेपानभासुरः सप्ततालासमुच्चेता वालिहृत्कापि संवृतः वायुसूनुकृतसेवास्तप्तपम्पाकुशासनः उदन्वत्तीरघाशूरो विभीषणवरप्रदः सेतुकृत्यैतः प्राप्ता लङ्को लङ्कारवान् स्वयम् अतिकाया शिरच्छेता कुम्भकर्णविभेदनः दशकण्ठा शिरोध्वंसी जाम्बवत्मुखावृतः जानकीशासुराध्यक्षा साकेतेशा पुरातनः पुण्यश्लोको वेदवेद्या स्वामितीर्थानिवासकः लक्ष्मीसराकेलिलोलो लक्ष्मीशोलोकरक्षकः देवकी गर्भसम्भूतो यशोदेक्षणलालितः वसुदेवाकृतस्तोत्रो नन्दगोपामनोहरः चतुर्भुजा कोमलाङ्गो गदवान्नीलकुन्तलः पूतना प्राणसंहर्ता तृणवर्ता विनाशनः गर्गोरोपितनामाङ्को वासुदेवो ह्यदोक्षजः गोपिकास्तन्यपायी च बलभद्रानुजोच्युतः वयाग्रानकभूषच्च वत्सजित्वस्तवर्धनः क्षीरसाराशनरतो दधिभाण्डाप्रमर्दनः नवनीतापहर्ता च नीलनीराधवासुरः अभिरादृष्टदौर्जन्यो नीलपद्मानिबाननः
मातृदर्शितविश्वास्य उलूकालानिबन्धनः नलकूबारशापान्तो गोधूलिच्छुरिताङ्गकः गोसङ्गरक्षको श्रीशो बृन्दारण्यानिवासकः वत्सान्तको बकद्वेषी दैत्याम्बुदा महानिलः महजागरचण्डाग्निशर्कटा प्राणकण्टकः इन्द्रसेव्या पुण्यगात्रा करजिच्छण्डदीतिथिः तालपक्वा फालाशी च कालिया फणिदर्पः नागपत्नीस्तुतिप्रीता प्रलम्बासुरकण्डनः दावाग्निफलसंहारी फलहारी गदाग्रजः गोपाङ्गानाचेलचोरा पातो लीलाविशारदः वंशगाना प्रवीणच्च गोपीहस्ताम्बुजार्चितः मुनिपत्न्या हृताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनाद्रिसन्दर्ता सङ्क्रन्दानतमोपः सदुद्यानाविलासी च रसक्रीडापरायणः वरुणाभ्यर्चितो गोपी प्रार्थिता पुरुषोत्तमा अक्रूरस्तुतिसम्प्रीता कुब्जा यौवनदायका मुष्टिकोरा प्रहरी च चानुरोदरधारणः मल्लयुद्धाग्रगण्यच्च पितृबन्धानमोचकः मत्तमाताङ्गपञ्चस्य कंसग्रीवानिकृन्तनः उग्रसेना प्रतिष्ठाता रत्नसिंहासनस्थितः कालनेमी कलाद्वेषी मुचुकुन्दावरप्रदः साल्वसेवितदुर्दर्शा राजस्मया निवारणः रुक्मिगर्वापहारी च रुक्मिणीनयनोत्सवा प्रद्युम्ना जनकाकामी प्रद्युम्नो द्वारकाधिपः मान्यहर्ता महामायो जाम्बवद्रुतसङ्गरः जम्बूनादाम्बराधरो गम्यो जाम्बवती विभुः कालिन्दी प्रतिथा रामा केलिर्गुञ्जावतंसकः मन्दरासुमनोभास्वान् शचीशाभीष्टदायकः सत्राजिन्मनसोल्लासी सत्यजानीषु भावः शतधन्वाहरा सिद्धा पाण्डवा प्रियकोत्सवा भद्रप्रिया सुभद्राया भ्राता नाग्नाजिती विभुः किरीटाकुण्डलाधरः कल्पवल्लवलालितः भीष्मै प्रणयभाषावान् मित्रविन्दादिपोपयः स्वमूर्तिकेलिसम्प्रीतो लक्ष्मणोदारमानसः प्राज्ञोतिषादिपस्वन्ति तस्यैन्यान्तकरो मृतः भूमिस्तुतो भूरिभूगो भूषणाम्बरसंयुतः बहुरामकृताह्लोदा गन्धमाल्यानुलेपनः नारददृष्टचरितो देवेशो विश्वराड्गुरुः बाणबाहुविदारच्च तापज्वरविनाशकः उषोद्धर्षयिता व्यक्ता शिववाक्तुष्टमानसः महेशज्वरसंस्तुत्य शीतज्वरभयन्तकः मृगराजोद्धराकच्छ प्रौण्डकादिवदोद्युतः विविधाक्षरलोद्विग्न ब्रह्मणेषु दयापरः जरासन्धाबलद्वेषी कैशिदैत्याभयङ्करः चक्रिचैद्यन्तका सभ्यो राजबन्धाविमोचकः राजसूयाहविर्भोक्ता स्निग्धाङ्गशुभलक्षणः दानभक्षणसम्प्रीता कुचेलाभीष्टदायकः सत्त्वादिगुणगम्भीरो द्रौपदीमानरक्षकः भीष्मध्येयो भक्तवश्यो भीमपूज्यो दयानिधि दन्तवक्त्राशिरच्छेत्ता कृष्णा कृष्णसखा स्वराट् वैजयन्ती प्रमोदी च बर्हिबर्हा विभूषणः
पार्थकौरवसन्धानाकारि दुःशासनन्तकः बुद्धो विशुद्धसर्वज्ञ क्रतुहिंसाविनिन्दकः त्रिपुरस्त्रीमानभङ्गः सर्वशास्त्रविशारदः निर्विकारो निर्ममश्च निराभासो निरामयः जगन्मोहकधर्मी च दिग्वस्त्रो दिक्पतीश्वरः कल्किम्लेच्छा प्रहर्ता च दुष्टनिग्रहकारकः धर्मप्रतिष्ठकारी च चतुर्वर्ण्या विभागकृत् युगान्तको युगाक्रान्तो युगकृद्युगभासकः कामारी कामकारी च निष्कामा कामितार्थता भर्गो वरेण्यसवितुषारङ्गी वैकुण्ठमन्दिरः हयग्रीवा कैटभारी ग्रहग्नो गजरक्षकः सर्वसंशयविच्छेत्ता सर्वभक्ता समुत्सुका कापर्दी कामहरी च कलाकाष्ठस्मृतिस्तुतिः अनादिरा प्रमेयौजो प्रधानः सन्निरूपकः निर्लेपो निष्प्रहो सङ्गो निर्भयो नीतिपारगः निष्प्रेष्यो निष्क्रिया शान्तो निष्प्रपञ्चो निधिर्नयः कर्म्यकर्मी विकर्मी च कर्मेप्सु कर्मभावनः कर्माङ्गा कर्मविन्यासो महाकर्मी महाव्रतिः कर्मभुक् कर्मफलदा कर्मेश कर्मनिग्रहः नरो नारायणो दान्ता कपिला कामदा शुचिः तप्तजप्ता क्षमालावान् गन्धनेतालयो गतिः शिष्टो दष्ट्रा रिपुद्वेष्टा रोष्टा वेष्टा महानटः रोर्धा भोर्धा महायोद्धा श्रद्धावान् सत्यधीशुभः मन्त्रिमन्त्रो मन्त्रगम्यो मन्त्रकृत्परमन्त्रहृत् मन्त्रभृन्मन्त्रफलदो मन्त्रेषु मन्त्रविग्रहः मन्त्राङ्गो मन्त्रविन्यासो महामन्त्रो महाक्रमः स्थिरधी स्थिरविज्ञान स्थिरप्रज्ञा स्थिरासनः स्थिरयोगा स्थिराधारा स्थिरमार्गा स्थिरागमः निःश्रेयसो निरिहोऽग्निर्निरवध्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्दम्भो निरसूयकः अनन्तोऽनन्तबहुरूरोरनन्तग्रीरनन्तदृक् अनन्तवक्त्रनन्ताङ्गो नन्तरूपो ह्यनन्तकृत् ऊर्ध्वरेता ऊर्ध्वलिङ्गो हृद्वमूर्धोर्ध्वशाखः ऊर्ध्वरक्षी च हृद्वज्वाला निराकुला बीजं बीजप्रदो नित्यो निदानं निष्कृतिकृतिः महनानियन् गरिमा सुषामा चित्रमालिकः नभस्पृग्नभसो ज्योतिर्नभस्वान्नीर्नभानभः अभुर्विभुष्प्रभुशम्भुर्महीयान् भूर्भुवाक्पुतिः महानन्दो महाशूरो महोराशिर्महोत्सवः महाक्रोधो महाज्वालो महाशान्तो महागुणः सत्यव्रता सत्यपरा सत्यसन्धा सताङ्गतिः सत्येषा सत्यसङ्कल्पा सत्यचारित्रलक्षणः अन्तश्चरो ह्यन्तरात्मा परमात्मा चिदात्मकः रोचनो रोचमानश्च साक्षिशौरिर्जनार्दनः मुकुन्दो नन्दनिष्पन्द स्वर्णबिन्दुपुरन्दरः अरिन्दमा सुमन्दच्च कुन्दमान्दारः सवान् स्यन्द्यानारूढचण्डाङ्गो ह्यनन्दीनन्दनन्दनः अनसूयानन्दनो त्रिनेत्रानन्दसुन्दवान् शङ्खवान् पङ्कजाकरः कुङ्कुमाङ्को जयाङ्कुशः अम्बोजामकरन्दाढ्यो निष्पङ्को गरुपङ्किलः इन्द्रचन्द्रारतचन्द्रोतिचन्द्रचन्द्रभासकः उपेन्द्र इन्द्रराजच्च वागीन्द्रचन्द्रलोचनः
प्रत्याक् परात् परं धाम परमात्मा परात् परः अपारवाक् पारगामी पारवारा परावरः सहस्वानार्दधाता च सहना साहसी जैः तेजस्वी वायुविशिकी तपस्वी तापसोत्तमः ऐश्वर्योद्भूतिकृद्भूतिरैश्वर्याङ्गकलापवान् अम्बोधीशायि भगवान् सर्वज्ञ सामपारगः महायोगी महाधीरो महाभोगी महाप्रभुः महावीरो महातुष्टिर्महापुष्टिर्महागुणः महादेवो महाबाहुर्महाधर्मो महेश्वरः समीपगो दूरगामी स्वर्गमार्गनिरर्गलः नगो नगधरो नागो नागेशो नागपालकः हिरण्मया स्वर्णरेता हिरण्याक्षी हिरण्यदः गुणगण्या शरण्यश्च पुण्यकीर्तिपुराणगः जन्यभृज्जन्यसन्नद्धो दिव्यपञ्चायुधो वशिः दौर्जन्यभङ्गपूर्जन्य सौजन्यनिलयो लयः जलन्धरान्तको भस्मै दैत्यनाशी महामनः श्रेष्ठस्रविष्टो दाशिष्टो गर्विष्ठो गरुडध्वज श्रेष्ठो दविष्टो वर्चिष्ठो द्रागियान् प्रणवाफनिः साम्प्रदायकरस्वामी सुरेशो माधवो मधुः निर्निमेषो विधिर्द्वेष बलवान् जीवनं बलिः स्मर्ता स्त्रोता विकर्ता च ध्याता नेता समो समः होता पोता महावक्ता रन्ता मन्ता कलान्तकः दातग्रहैता माता नियन्तानन्तवैभवः गोप्ता गोपयिता हन्ता धर्मजागरिता द्रवः कर्तक्षेत्रकरक्षेत्र प्रदक्षेत्रज्ञ आत्मवेत् क्षेत्री क्षेत्रहर क्षेत्र प्रियक्षेमकरो मरुत् भक्तिप्रदो मुक्तिदायी भक्तिदो मुक्तिदायकः शक्तियज्ञौक्तिकः स्वर्गी सूक्तिराम्नाय सूक्तिगः धनञ्जयो धनाध्यक्षो धनिको धनदाधिपः महाधनो महामानी दुर्योधनाभिमानितः रत्नाकरो रत्नरोचि रत्नगर्भश्रयशुचिः रत्नसानुनिधिर्मौली रत्नभारत्नकङ्कणः अन्तर्लक्ष्योऽन्तरभ्यासी चान्तर्ध्येयोजितासनः अन्तरङ्गोदयां वाञ्छाह्यन्तर्मयो महार्णवः सरसा सिद्धरासिका सिद्धिसाध्या सदा गतिः आयुप्रदो महायुष्मानच्चिष्मानौषधीपतिः अष्टश्रीरष्टभागोष्टाककुब्ज्वाप्ता यशोव्रतिः अष्टापदा सुवर्णाभो ह्यष्टमूर्तिस्त्रिमूर्तिमान् अस्वप्ना स्वप्नगा स्वप्ना सुस्वप्ना फलदायका दुःस्वप्ना ध्वंसको ध्वंसा दुर्निमित्ता शिवङ्करा सुवर्णा वर्णसम्भाव्यो वर्णितो वर्णसम्मुखः सुवर्णामुखरीतिरा शिवध्याता पदाम्बुजः दाक्षायणी वचः सुष्णो दुर्वासो दुष्टृगोचरः अम्बरीषव्रतप्रीतो महाकृत्तिविभञ्जनः महाभिचारकादंसे कालसर्पाभयान्तकः सुदर्शनाकालमेघश्यामश्रीमन्त्रभावितः हेमाम्बुजारसस्नायी श्रीमनोभाविताकृतिः श्रीप्रदत्तम्बुजस्वग्री श्रीकेली श्रीनिधिर्भवः श्रीप्रदो वामनो लक्ष्मीनायकच्चा चतुर्भुजः सन्तृप्ता सर्पितस्थिता स्नातृसौख्यप्रदर्शकः
अगस्त्यस्तुतिसंहृष्णो दर्शिता व्यक्तभावनः कपिलार्ची कपिलवान् सुस्नाता सुविपाटनः वृषा कपि कपिस्वामी मनोऽन्तः स्थिरविग्रहः वह्निप्रियोऽर्थसम्भाव्यो जनलोकाविदायकः वह्निप्रभो वह्नितेजः शुभाभीष्टप्रदो यमिः वारुणाक्षेत्रनिलयो वरुणो वारणार्चितः वायुस्थानाकृता वासो वायुगो वायुसंवृतः यमान्तको बीजननो यमलोकानिवारणः यमिनामग्रगण्यच्च संयमीयमभावितः इन्द्रोद्यानसमीपस्थ इन्द्रदृग्विषयप्रभुः यक्षराजसरसीवासो यक्षायानिधिकोशकृत् स्वामितीर्थकृतावासा स्वामिध्येयो ह्यदोक्षजः वराहत्यक्षतीर्थाभिसेविताङ्घ्रिसरोरुहा पाण्डुतीर्थाभिषक्ताङ्गो युधिष्ठिरवरप्रदः भीमान्तकरणारूढा श्वेतवाहनसख्यवान् नकुलाभयधौमाद्री सहदेवाभिवन्दितः कृष्णाशपथसन्धाता कुन्तिस्तुतिरतोदमिः नारदादिमुनिस्तुत्यो नित्यकर्मापरायणः दर्शिता व्यक्तरूपच्च वीणानादा प्रमोदितः षट्कोटितीर्थचर्यावान् देवतीर्थाकृताश्रमः बिल्वामलजलस्नायी सरस्वत्यम्बुसेवितः तुम्बुरूदकसंस्पर्श जनचित्तातमोपः मत्स्यवामानकूर्मादितीर्थराजा पुराणभृत् चक्रधेया पदाम्बोजा शङ्खपूजितपादुकः रामतीर्थविहारी च बलभद्रा प्रतिष्ठितः जमदग्न्यसरस्तीर्थ जलसेचनतर्पितः पापापहारिकीलाला सुस्नातागविनाशनः नवो गङ्गाभिषिक्तच्च नागतीर्थाभिषेकवान् कुमारारततीर्थस्थो वटुवेषासुमेखलः वृद्धस्य सुकुमारत्वप्रदा सौन्दर्यवान् सुखी प्रियं वदो महाकुक्षिर्वीक्षाकुलानन्दनः नीलगोक्षीरधारापुर्वराहचलनायकः भरद्वाजा प्रतिष्ठावान् बृहस्पतिविभावितः अञ्जनाकृतपूजावान् आञ्जनेयाकरार्चितः अञ्जनाद्रिनिवासच्च मुञ्जकेशा पुरन्दरः किन्नरद्वयसम्बन्धी बन्धमोक्षप्रदायकः वैखानसमकारम्भो वृषज्ञेयो वृषाचलः वृषकाया प्रभेत्ता च क्रीडनाचारसम्भ्रमः स्ववर्चालयविन्यस्ता राज्यो नारायणप्रियः दुर्मेधो भञ्जकप्राज्ञो ब्रह्मोत्सवामहोत्सुकः भद्रासुराशिरच्चेत्ता भद्रक्षेत्रा सुभद्रवान् मृगयाक्षीणसन्नाः शङ्कराजस्य तुष्टिदः स्थाणुस्थो वैनतेयाङ्गा भावितो ह्यशरीरवान् भोगीन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्रार्कच्छटाभास्वाद्विमानान्तस्थितो गुणिः विश्वक्सेनकृतस्तोत्रसनन्दानवरीकृतः जाह्नव्याधिनदीसेव्या सुरेशाद्याभिवन्दितः सुराङ्गानानृत्यपरो गन्धर्वोद्गयनप्रियः राकेन्दुसङ्काशनककोमलाङ्घ्रिसरोरुहा कच्चापाप्रपदाकुन्द गुल्फकस्वच्छकूर्परः मेदुरास्वर्णवस्त्राढ्य कटिदेशस्तमेकलः
प्रोल्लसुच्चारिकापास्वात् कटिदेशाशुभङ्करः अनन्ता पद्मजस्तानानाभिरोक्ते कमालिकः मन्दाराचाम्पेयमाली रत्नाभरणसंवृतः लम्बयज्ञोपवीति च चन्द्रश्रीकण्डलेपवान् वरदोभयदच्छग्रीशङ्की कौस्तुभदीप्तमान् श्रीवत्साङ्गीतवक्षास्को लक्ष्मीसंश्रितहृत्कटः नीलोत्पलानिभाकरा शोणाम्भोजनमाननः कोटिमन्मदलावण्यचन्द्रिकास्मितपूरितः सुधास्वच्छोर्ध्वपुण्ड्रच्च कस्तूरीतिलकाञ्चितः पुण्डरीकेक्षणस्वच्छो मौलिशोभाविराजितः पद्मस्तापद्मनाभच्च सोममण्डलगोबुधः वह्निमण्डलगः सूर्यमण्डलसंस्थितः श्रीपतिर्भूमिजानिच्च विमलाद्याभिसंवृतः जगत्कुटुम्बजनिता रक्षकाकामितप्रदः अवस्थात्रययन्ता च विश्वतेजस्वरूपवान् ज्ञाप्तिर्ज्ञेयो ज्ञानगम्यो ज्ञानातीतासुरातीतगः ब्रह्माण्डान्तर्बहिर्व्याप्तो वेङ्कटाद्रिगदाधरः वेङ्कटाद्रिगदाधर ॐ नमः इति एवं श्रीवेङ्कटेशस्य कीर्तनं परमाद्भुतम्।